इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी वन्दे मातरम् इत्यस्य प्रशंसां कुर्वन् अकथयत् यत् वन्दे मातरम् इति मन्त्रं भारतमात्रे ऊर्जास्वप्नं सङ्कल्पः च अस्ति। नवदिल्ल्यां राष्ट्रगीतस्य वन्दे मातरम् इत्यस्य 50-उत्तरैकशततम्याः वर्षपूर्त्यवसरे स्मरणोत्सवस्य उद्घाटनम् अकरोत्। बिहार विधानसभा निर्वाचनस्य द्वितीयस्य अन्तिमस्य च चरणस्य निर्वाचनस्य प्रचारः चरमोत्कर्षं प्राप्नोत्। दलनेतारः प्रचाराभियाने रताः सन्ति। सर्वोच्च न्यायालयः सार्वजनिकस्थलानि कुक्कुरैः अन्यपशुभिः च रक्षितुम् अवरोधान् प्रतिष्ठापनाय दिङ्निर्देशान् अयच्छत्। भारतं मेलिसा चक्रवातेन प्रभाविताय जमैकादेशाय मानवीयसाहाय्यं प्रायच्छत्। अपि च भारतीय ऋतुविज्ञान विभागः अनुमानं प्रकटितवान् यत् आगामिषु 48 होरासु मध्यभारतक्षेत्रेषु तापमाने 2 डिग्री मिततः 4 डिग्री मितं यावत् न्यूना भवितुं शक्नोति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां राष्ट्रगीतस्य वन्दे मातरम् इत्यस्य 50-उत्तरैकशततम्याः वर्षपूर्त्यवसरे स्मरणोत्सवस्य उद्घाटनम् अकरोत्। अस्मिन् अवसरे प्रधानमन्त्रिणा स्मारकमुद्रिकायाः मुद्रायाः च विमोचनमपि कृतम्। सः वन्दे मातरम् 150.in इति अन्तर्जालसङ्केतस्य अपि उद्घाटनम् अकरोत्, यत्र नागरिकाः राष्ट्रगीतस्य गायनं कृत्वा वीडियो इति संस्थाप्य प्रमाणपत्रं प्राप्तुं शक्नुवन्ति। नवदिल्ल्याम् इन्दिरागान्धी इण्डोर स्टेडियम इति क्रीडाङ्गणे कार्यक्रमं सम्बोधयन् प्रधानमन्त्री अवदत् यत् वन्दे मातरम् इति मन्त्रम् ऊर्जास्वप्नं सङ्कल्पः च अस्ति। सः एतत् मन्त्रं भारतमातुः भक्त्याराधनयोः कृते प्रशंसितवान्। यन्मन्त्रम् इतिहासं प्रति पुनः नयति, वर्तमानम् आत्मविश्वासेन पूरयति तथा च भविष्याय नूतनं साहसं प्रयच्छति। यथा किमपि सङ्कल्पं साधयितुं शक्यते तथा च किमपि लक्ष्यं नास्ति यत् साधयितुं न शक्यते। हमें इस सदी को भारत की सदी बनाना है। ये सामर्थ्य भारत में है। ये सामर्थ्य भारत के 140 करोड़ लोगों में है। हमें इसके लिए खुद पर विश्वास करना होगा। दुनिया का सबसे बड़ा डेमोग्राफी एडवांटेज हमारे पास। गुरुदेव रवीन्द्रनाथ टैगोर वर्यः एकदा उक्तवान् यत् बङ्किमचन्द्रस्य आनन्दमठः न केवलम् उपन्यासः अस्ति, एतत् स्वतन्त्र भारतस्य स्वप्नः अपि अस्ति। बङ्किमचन्द्र चट्टोपाध्यायः इत्यनेन लिखितस्य प्रत्येकस्य शब्दस्य गहनः अर्थः अस्ति। वन्दे मातरमिति गीतं प्रत्येकं युगे प्रासङ्गिकम् इति अस्ति। प्रधानमन्त्री दृढतया अवोचत्। वंदे मातरम कहता है अबला के नमाये तबले बहुबल धारिणी नमामि तारिणी रिपुदल वारिणी वंदे मातरम। वंदे मातरम अर्थात अपार शक्ति धारण करने वाली भारत माँ संकटों से पार भी कराने वाली और शत्रुओं का विनाश भी कराने वाली है। बंकिम बाबू के पूरे मूल गीत की पंक्तियां है, तुम ही दुर्गा 10 प्रहरण धारिणी कमला कमल दल विहारिणी वाणी विद्यादायिनी नमामि त्वं नमामि कमलाम अमलाम अतुलाम सुजलाम शुभलाम मातरम वन्दे मातरम। नवदिल्ल्याः उपराज्यपालः विनयकुमार सक्सेना, केन्द्रीय संस्कृति पर्यटन मन्त्री गजेन्द्र सिंह शेखावतः, नवदिल्ल्याः मुख्यमन्त्री रेखा गुप्ता च अस्मिन् कार्यक्रमे भागम् अगृह्णन्। सुविख्यातः बांग्लाकवि उपन्यासकारः च बङ्किमचन्द्र चटर्जी इत्यनेन लिखितं वन्दे मातरं भारतस्य जागरणस्य प्रतीकरूपेण वर्तते। यथा यथा ब्रिटिश औपनिवेशिक शासनेन स्वबन्धनं दृढीकृतं तथा तथा वन्दे मातरं भारतस्य स्वातन्त्र्य आन्दोलने स्वरम् अवाप्नोत्। कालान्तरे वन्दे भारतम् इति स्वातन्त्र्ययोद्धॄणां सामूहिकः घोषः अभवत्। मातृभूमिं प्रति प्रेमस्य भक्तेः च प्रतीकः, वैदेशिकशक्तिं विरुध्य प्रतिरोधस्य च घोषः अभवत्। ध्यानास्पदं वर्तते यत् एतत् देशभक्तिगीतं संस्कृतभाषायां लिखितम् आसीत्। बिहार विधानसभा निर्वाचनस्य द्वितीयस्य अन्तिमस्य च चरणस्य निर्वाचनस्य प्रचारः चरमोत्कर्षं प्राप्नोत्। एनडीए महागठबन्धन इत्येतयोः दलयोः वरिष्ठनेतारः प्रमुखप्रचारकाः च अन्यदलनेतृभिः सह मतदानक्षेत्रेषु भ्रमणं कुर्वन्तः सन्ति। औरंगाबाद जनपदे एकां जनसभां सम्बोधयन् भाजपादलस्य वरिष्ठनेता प्रधानमन्त्री च नरेन्द्र मोदी अकथयत् यत् एनडीए दलम् एव विकसितस्य बिहारस्य निर्माणं करिष्यति। सः अकथयत् यत् बिहारः एनडीए दलस्य घोषणापत्रे विश्वसिति। सः आरोपं प्रख्यापितवान् यत् कांग्रेस राजदले केवलम् अपशब्दानां राजनीतिं कुरुतः।
आरजेडी कांग्रेस ने बिहार के युवाओं को भ्रमित करने की बहुत कोशिश की, लेकिन उनकी सारी प्लानिंग फेल हो गई। इसका एक बहुत बड़ा कारण है बिहार का जागरूक नौजवान। बिहार का नौजवान ये देख रहा है कि आरजेडी कांग्रेस वालों के इरादे क्या है। भभुआ जनपदे एकाम् अन्यां जनसभां सम्बोधयन् प्रधानमन्त्री आरोपं प्रख्यापितवान् यत् राजद कांग्रेस दले बिहारस्य युवानः पथभ्रष्टं कर्तुम् अनेकान् प्रयासान् अकुरुतान्, परञ्च तयोः एताः योजनाः विफलीभूताः। सीमाचल, मगध, शाहबाद, चम्पारण इत्येतेषु मण्डलेषु विभिन्नेषु दलानां नेतारः सघनानि निर्वाचन अभियानानि आचरन्ति। एनडीए इत्यस्य अभ्यर्थिनां समर्थनाय जमुईनगरे निर्वाचन समारोहं सम्बोधयन् भाजपादलस्य वरिष्ठः नेता केन्द्रीय गृहमन्त्री अमित शाह च अवदत् यत् एतत् निर्वाचनं बिहारस्य विकासस्य दिङ्निर्धारणं करिष्यति। कांग्रेस दलस्य नेता राहुल गान्धीवर्यः बांकानगरे महागठबन्धन दलस्य अभ्यर्थिनां कृते जनसभां सम्बोधयत्। श्री गान्धी अवदत् यत् बिहारस्य जनाः स्व अधिकारविषये अवगताः सन्ति। आरजेडी दलस्य नेता तेजस्वी प्रसाद यादवः अररिया नगरस्य जोकीहाट नगरे निर्वाचन समारोहं समबोधयत्। सः अवदत् यत् यदि महागठबन्धन सर्वकारस्य निर्माणं करोति तर्हि योग्यमहिला लाभार्थिनां कृते माई बहिन योजनायाः अन्तर्गतं 30,000 रूप्यकाणि प्रदास्यन्ते। विधानसभा निर्वाचनस्य द्वितीये तथा अन्तिमे चरणे नवम्बर मासस्य 11 दिनाङ्के 20 मण्डलेषु 22,100 विधानसभा क्षेत्रेषु मतदानं भविष्यति। मतानां गणना नवम्बर मासस्य 14 दिनाङ्के भविष्यति। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सर्वोच्च न्यायालयः अद्य अनेकान् निर्देशान् प्रायच्छत् येन प्रमुखेषु सार्वजनिकस्थलेषु नागरिकाः निराश्रयेभ्यः कुक्कुरेभ्यः रक्षिताः स्युः। सहैव सार्वजनिकस्थलानि, राजमार्गाणि च आश्रयहीनेभ्यः पशुभ्यः विमुक्तानि स्युः। देशे आश्रयहीनानां पशूनां प्रबन्धनम् उद्देश्य स्वतः संज्ञानं स्वीकुर्वन् न्यायमूर्तिः विक्रमनाथः, न्यायमूर्ति सन्दीप मेहता, न्यायमूर्ति NV अंजारिया इत्येतेषां पीठः आदेशम् अयच्छत् यत् आश्रयहीनानां कुक्कुराणां प्रवेशम् अवरोद्धुं प्रत्येकं शैक्षणिक संस्थानेषु, चिकित्सालयेषु, सार्वजनिक खेल परिसरेषु, बस स्थात्रेषु, रेलवे स्थात्रेषु च उचितावरोधकाः प्रतिष्ठापितव्याः। भारतं मेलिसा चक्रवातेन प्रभाविताय जमैका देशाय मानवीय साहाय्यं प्रायच्छत्। सामाजिकमाध्यमेन जमैका देशे भारतीय उच्च आयोगः अवदत् यत् यः भारतीय वायुसेनायाः विमानमाध्यमेन प्रायः 20 टन् मितं मानवीय साहाय्यं तथा आपद निवारण सामग्र्यः च कैरेबियन राष्ट्राय प्रेषिताः सन्ति। आयोगः अवदत् यत् उपशमन सामग्रीषु भीष्म इति विशिष्टाघात चिकित्सा विभाग अपि च चक्रवातात् अनन्तरम् उद्धारकार्याणि कर्तुम् अन्यानि आवश्यकानि आपूर्तयः च सन्ति। भारतमद्य पाकिस्तानं विरुध्य आरोप्यं प्रख्यापयत् यत् तस्य गुप्तावैध परमाणु गतिविधयः तस्य इतिहासानुरूपं सन्ति, यानि दशकेभ्यः अवैधायाते निर्यात नियन्त्रणोल्लङ्घने, गुप्त सहयोगे, परमाणु प्रसारे च केन्द्रिताः सन्ति। अद्य अपराह्ने नवदिल्ल्यां वार्ताहरान् संसूचयन् विदेश मन्त्रालयस्य प्रवक्ता रणधीर जायसवाल प्रोक्तवान् यत् भारतं सर्वदा अन्ताराष्ट्रिय समुदायस्य ध्यानं पाकिस्तानस्य एतादृशान् कार्याचरणान् प्रति आकर्षितम् अकरोत्। पाकिस्तान की गुप्त और गैर कानूनी परमाणु गतिविधियां उसके पुराने इतिहास से मेल खाती है, जो कि दशकों की तस्करी, निर्यात नियंत्रण के उल्लंघन, गुप्त साझेदारियां, AQ खान नेटवर्क और परमाणु प्रसार का और बढ़ाना पर आधारित रहा है। भारत ने पाकिस्तान के रिकॉर्ड के इन पहलुओं पर हमेशा दुनिया का ध्यान आकर्षित किया है। इसी पृष्ठभूमि में हमने पाकिस्तान के परमाणु परीक्षण पर राष्ट्रपति ट्रंप की टिप्पणी को नोट किया है। भारतीय ऋतुविज्ञान विभागः अनुमानं प्रकटितवान् यत् आगामिषु 48 होरासु मध्य भारतीय क्षेत्रेषु तापमाने 2 डिग्री मिततः 4 डिग्री मितं यावत् न्यूनता भवितुं शक्नोति इति वार्ताः।